व्यासंभृतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताग्रे तस्य तुष्ट्वा विदधद्रूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुकं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेव विदित्वा मृत्युमेति जान्नां नान्यपन्था विद्यते अनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरा तस्मिन् तस्सुर्विश्वानि विश्वा ओम जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्राह्मण जनयन्त देवा अग्रे तदब्रुवन्न जस्त्वैवं ब्राह्मणो विद्या तस्य देवा असन्मसे श्रीश्चते लक्ष्मी च पत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्नु व्याप्तं मयि स्नन्निकानं मयि खान सर्वलोकं मयि खान